नमस्कार दोस्तों, कार्मिकोलॉजी चैनल में आपका स्वागत है। आज मैं आपके लिए बहुत ही खास वीडियो लेकर आई हूँ जिसमें हम महादेव के 1000 नामों की चर्चा करेंगे। महादेव की महिमा तो अपरंपार है। महादेव के इन 1000 नामों का वर्णन करके, चिंतन करके, केवल श्रवण मात्र से ही महादेव प्रसन्न हो जाते हैं। तो महादेव के इन 1000 नामों का वर्णन करके आप अपनी कोई भी इच्छा पूरी कर सकते हैं। आइए देर ना करते हुए सीधा वीडियो पर चलते हैं और महादेव के 1000 नामों का वर्णन करते हैं। शिवः हरः मृडः पुष्करः पुष्पलोचनः अर्धिगम्यः सदाचारः शर्वः शंभुः महेश्वरः चंद्रापीडः चंद्रमौलिः विश्वम्भरेश्वरः वेदांतसार संधोः कपाली नीललोहितः ध्यानाधारः अपरिच्छेद्यः गौरीभर्ता गणेश्वरः अष्टमूर्तिः विश्वमूर्तिः त्रिवर्गस्वर्गसाधनः ज्ञानगम्यः दृढ़प्रज्ञः देवदेवः त्रिलोचनः वामदेवः महादेवः पटुः परिवृढः दृढ़ः विश्वरूपः विरूपाक्षः वागीशः शुचिसत्तमः सर्वप्रमाणसंवादी वृषाकः वृषवाहनः ईशः पिनाकी खट्वांगी चित्रवेशः चिरंतनः तमोहरः महायोगी गौप्ता ब्रह्मा धूर्जटिः कालकालः कृतिवासः सुभगः प्रणवात्मकः उन्नध्रः पुरुषः जुष्यः दुर्वासः पुरुषासनः दिव्यायुधः स्कंदगुरुः परमेष्ठिः परात्परः अनादिमध्यनिधनः गिरीशः गिरिजाधवः कुबेरबन्धुः श्रीकंठः लोकवर्णोत्तमः मृदुः समाधिवेद्यः कोदंडी नीलकंठः परश्वधी विशालाक्षः मृगव्याधः सुरेशः सूर्यतापनः धर्मधाम क्षमाक्षेत्रं भगवान भगनेत्रभित् उग्रः पशुपतिः तार्क्ष्यः प्रियभक्तः परंतपः दाता दयाकरः दक्षः कपर्दी कामशासनः श्मशाननिलयः सूक्ष्मः श्मशानस्थः महेश्वरः लोककर्ता मृगपतिः महाकर्ता महोषधिः उत्तरः गोपतिः गोप्ता ज्ञानगम्यः पुरातनः नीतिः सुनीतिः शुद्धात्मा सोमः सोमरतः सुखी सोमपः अमृतपः सौम्यः महातेजः महाद्युतिः तेजोमयः अमृतमयः अन्नमयः सुधापतिः अजातशत्रुः आलोकः संभाव्यः हव्यवाहनः लोककरः वेदकरः सूत्रकारः सनातनः महर्षि कपिलाचार्यः विश्वदीप्तिः त्रिलोचनः पिनाकपाणिः भूदेवः स्वस्तिदः स्वस्तिकृत सुधीः धात्रधामा धामकरः सर्वगः सर्वगोचरः ब्रह्मसृक् विश्वसृक् सर्गः कर्णिकारप्रियः कविः शाखः विशाखः गोशाखः शिवः भिषगनुत्तमः गंगप्लवोदकः भव्यः पुष्कलः स्थपतिः स्थिरः विजितात्मा विधेयात्मा भूतवाहनसारथिः सगणः गणकायः सुकीर्तिः छिन्नसंशयः
कामदेवः कामपालः भस्मोद्धूलितविग्रहः भस्मप्रियः भस्मशायी कामी कान्तः कृतागमः समावर्तः अनिवृत्तात्मा धर्मपुञ्जः सदाशिवः अकल्मषः चतुर्बाहुः दुरावासः दुरासदः दुर्लभः दुर्गमः दुर्गः सर्वायुधविशारदः अध्यात्मयोगनिलयः सुतन्तुः तन्तुवर्धनः शुभांग लोकसारंग जगदीशः जनार्दनः भस्मशुद्धिकरः मेरुः ओजस्वी शुद्ध विग्रह असाध्यः साधुसाध्यः भृत्यमर्कटरूपधृक् हिरण्यरेतः पुराणः रिपुजिवहरः बलि महाहृदः महागर्तः सिद्धवृन्दारवन्दितः व्याघ्रचर्माम्बरः व्याली महाभूतः महानिधिः अमृताशः अमृतवपुः पाञ्चजन्यः प्रभञ्जनः पञ्चविंशतितत्त्वस्थः पारिजातः परावरः सुलभः सुव्रतः शूरः ब्रह्मवेदनिधिः निधि वर्णाश्रमगुरुः वर्णी शत्रुजित् शत्रुतापनः आश्रमः क्षपणः क्षामः ज्ञानवान् अचलेश्वरः प्रमाणभूतः दुर्गेयः सुपर्णः वायुवाहनः धनुर्धरः धनुर्वेदः गुणराशिः गुणाकारः सत्यः सत्यपरः अदीनः धर्मांगः धर्मसाधनः अनन्तदृष्टिः आनन्दः दण्डः दमयिता दमः अभिवाद्यः महामायः विश्वकर्मविशारदः वीतरागः विनीतात्मा तपस्वी भूतभावना उन्मत्वेषः प्रच्छन्नः जित्कामः अजित्प्रियः कल्याणप्रकृतिः कल्पः सर्वलोकप्रजापतिः तरस्वी तारकः धीमान् प्रधानः प्रभु अव्यय लोकपालः अंतर्हितात्मा कल्पादिः कमलेक्षणः वेदशास्त्रार्थतत्त्वज्ञः अनियमः नियताश्रयः चन्द्रः सूर्यः शनिः केतुः वरांगः विद्रुमच्छविः भक्तिवश्यः परब्रह्म मृगबाणार्पणः अनघः अद्रि अद्रयालयः कान्तः परमात्मा जगद्गुरुः सर्वकर्मालय तुष्ट मंगल्यः मंगलावृतः महातपः दीर्घतपः स्थविष्ठः स्थविरो ध्रुवः संवत्सरः व्याप्तिः प्रमाणं परमं तपः संवत्सरकर मंत्रप्रत्यय सर्वदर्शनः अजः सर्वेश्वरः सिद्धः महारेत्तः महाबलः योगी योग्यः महातेजः सिद्धिः सर्वादिः अग्रः वसुः वसुमनः सत्यः सर्वपापहरोहरः सुकीर्तिशोभनः श्रीमान् वेदांग वेदविन्मुनिः भ्राजिष्णुः भोजनं भोक्ता लोकनाथः दुराधरः अमृतः शाश्वतः शान्तः बाणहस्तः प्रतापवान् कमण्डलुधरः धन्वी अवाङ्गमनसगोचरः अतिनिन्द्रियो महामायः
सर्वावासः चतुष्पथः कालयोगी महानादः महोत्साहो महाबलः महाबुद्धिः महावीर्यः भूतचारी पुरंदरः निशाचरः प्रेतचारी महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमान् सर्वाचार्य मनोगतिः बहुश्रुतः अमहामायः नियतात्मा ध्रुवो ध्रुवः ओजस्ते ज्योद्युतिधरः जनकः सर्वशासनः नृत्यप्रियः नित्यनृत्यः प्रकाशात्मा प्रकाशकः स्पष्टाक्षरः बुद्ध मंत्र समान सारसंप्लवः युगादिकृद्युगावृतः गंभीरः वृषवाहनः ईष्टः अविष्टि ईष्टः अविशिष्टः शिष्टेष्टः सुलभः सारशोधनः तीर्थरूपः तीर्थनामा तीर्थदृश्यः तीर्थदः अपानिधि अधिष्ठानं दुर्जयः जयकालवित् प्रतिष्ठित प्रमाणज्ञः हिरण्यकवचः हरिः विमोचनः सुरगणः विद्येश्य बिन्दुसंश्रयः बालरूपः अवलोन्मतः अविकर्ता गहनः गुह करणं कारणं कर्ता सर्वबन्धविमोचनः व्यवसाय व्यवस्थानः स्थानदः जगदादिजः गुरुदः ललितः अभेदः भावात्मात्मनि संस्थितः वीरेश्वरः वीरभद्रः वीरासनविधि विराट वीरचूडामणिः वेत्ता चिदानन्दः नदीधरः आज्ञाधारः त्रिशूली शिपिविष्टः शिवालयः वालखिल्यः महाचापः तिग्मांशुः बधिरः खगः अभिरामः सुशर्णः सुब्रह्मण्यः सुधापतिः मघवान कौशिक गोमान विरामः सर्वसाधनः ललाटाक्ष विश्वदेह सारः संसारचक्रभृत अमोघदण्डः मध्यस्थः हिरण्य ब्रह्मवर्चसी परमार्थः परोमायी शंबरः व्याघ्रलोचनः रुचिः विरंचि स्वरबंधु वाचसपतिः अहर्पतिः रविः विरोचनः स्कंदः शास्तावस्वतो यमः युक्तिरुन्नतकीर्तिः सानुरागः परंजयः कैलासाधिपतिः कांतः सविता रविलोचनः विद्वत्तमः वीतभयः विश्वभर्ता अनिवार्यतः नित्यः नियतकल्याणः पुण्यश्रवणकीर्तनः दूरश्रवः विश्वसः ध्येयः दुःस्वप्ननाशनः उत्तारणः दुष्कृत्यः विज्ञेयः दुस्सह अभवः अनादिः भूर्भुवो लक्ष्मीः किरीटी त्रिदशाधिपः विश्वगोप्ता विश्वकर्ता रुचिरांगदः जननः जन्म आदिः प्रीतिमान नीतिमान धवः वसिष्ठः कश्यपः भानुः भीमः भीमपराक्रमः प्रणवः सत्पथाचार महाकोशः महाधनः
जन्माधिपः महादेवः सकलागमपारगः तत्त्वं तत्त्ववित् एकात्मा विभुः विश्वभूषणः ऋषिः ब्राह्मणः ऐश्वर्यजन्ममृत्युजरातिगः पञ्चयज्ञसमुत्पत्तिः विश्वेश्वरः विमलोदयः आत्मयोनिः अनाद्यन्तः वत्सलः भक्तलोकधृक् गायत्रीवल्लभः प्रांशु विश्वावासः प्रभाकरः शिशुः गिरिरथः सम्राट् सुशेषण सुरशत्रुः अमोघो अरिष्टनेमिः कुमुदः विगतज्वरः स्वयं ज्योतिस्तनु ज्योति आत्मज्योतिः अचञ्चलः पिङ्गलः कपिशमश्रुः भालनेत्रः त्रयीतनुः ज्ञानस्कन्दो महानीतिः विश्वोत्पत्तिः उपप्लवः भगो विवस्वान् आदित्यः योगपारः दिवसपतिः कल्याणगुणनामा पापः पुण्यदर्शनः उदारकीर्तिः उद्योगी सद्योगी सदसन्मयः नक्षत्रमाली नाकेशः स्वाधिष्ठानपदाश्रयः पवित्रपापाहारी मणिपुर नभोगतिः हतपुण्डरीकमासिनः शक्रः शान्तः वृषाकपिः उष्णः ग्रहपतिः कृष्णः समर्थः अनर्थनाशनः अधर्मशत्रुः अज्ञेयः पुरुहूतः पुरुश्रुतः ब्रह्मगर्भः बृहद्गर्भः धर्मधेनु धनागमः जगद्वित्तैषी सुगतः कुमारः कुशलागमः हिरण्यवर्णो ज्योतिष्मान् नानाभूतरतः ध्वनिः अरागः नयनाध्यक्षः विश्वामित्रः धनेश्वरः ब्रह्मज्योतिः वसुधामा महाज्योतिरनुत्तमः मातामहः मातृश्वा नभस्वान् नागहार्धृक् पुलस्त्य पुलः अगस्त्यः जातुर्कण्यः पराशरः निरावरणनिर्वारः वैरञ्च विष्टरश्रवः आत्मभुः अनिरुद्धः अत्रिः ज्ञानमूर्तिः महायशः लोकवीरागरणी वीरः चण्डः सत्यपराक्रमः व्यालाकल्पः महाकल्पः कल्पवृक्षः कलाधरः अलङ्करिष्णुः अचलः रोचिष्णु विक्रमोन्नतः आयुः शब्दपतिः वेगीप्लवनः शिखिसारथिः असंसृष्टः अतिथिः शक्रप्रमाथी पादपासनः वसुश्रवः हव्यवाः प्रतप्तः विश्वभोजनः जप्य जरादिश्मनः लोहितात्मा तनूनुपात बृहदश्वः नभो योनिः सुप्रतीकः तमिस्रः निदाघस्तपनः मेघः स्वक्षः परपुरञ्जयः सुखानिलः सुनिष्पन्नः सुरभिशिशिरात्मक वसंतो माधवः ग्रीष्मः नभस्यः बीजवाहनः अंगिरागुरुः आत्रेयः विमलः विश्ववाहनः पावनः सुमतिर्विद्वानः त्रैविद्यः वरवाहनः मनोबुद्धिरहंकारः क्षेत्रज्ञः क्षेत्रपालकः
जमदग्निः बलनिधिः विगालः विश्वगाल्वः अघोरः अनुत्तरः यज्ञः श्रेष्ठः निःश्रेयसप्रदः शैलः गगनकुन्दाभः दानवारिः अरिन्दम रजनीजनकश्चारुः निःशल्यः लोकशल्यधृक् चतुर्वेदः चतुर्भावः चतुरश्च चतुर्प्रियः आम्नायः समाम्नायः तीर्थदेवशिवालयः बहुरूपः महारूपः सर्वरूपश्च चराचरः न्यायनिर्णायको न्यायी न्यायगम्यः निरञ्जनः सहस्रमूर्धः देवेन्द्रः सर्वशस्त्रप्रभञ्जनः मुण्डः विरूपः विक्रान्तः दण्डी दान्तः गुणोत्तमः पिङ्गलाक्षः जनाध्यक्षः नीलग्रीवः निरामयः सहस्रबाहुः सर्वेशः शरण्यः सर्वलोकधृक् पद्मासनः परमज्योतिः पारम्पर्यफलप्रदः पद्मगर्भः महागर्भः विश्वगर्भः विचक्षणः परावर्ग्यः वरदः वरेण्यः महास्वनः देवासुरगुरुर्देवः देवासुरनमस्कृतः देवासुरमहामित्रः देवासुरमहेश्वरः देवासुरेश्वरः दिव्यः देवासुरमहाश्रयः देवदेवमयः अचिन्त्यः देवदेवात्मसंभवः सद्योनि असुरव्याघ्रः देवसिंहः दिवाकरः विबुध अग्रचर श्रेष्ठः सर्वदेवोत्तमोत्तमः शिवज्ञानरतः श्रीमान् शिखी श्रीपर्वतप्रियः वज्रहस्तः सिद्धखङ्गः नरसिंहनिपातनः ब्रह्मचारी लोकचारी धर्मचारी धनाधिपः नंदी नंदीश्वरः अनन्तः नग्नव्रतधर शुचिः लिंगाध्यक्षः सुराध्यक्षः योगाध्यक्षः युगावः स्वधर्मा स्वर्गतः स्वर्गस्वरः स्वरमयस्वनः बाणाध्यक्षः बीजकर्ता धर्मकृद्धर्मसंभवः दम्भ अलोभ अर्थविच्छम्भुः सर्वभूतमहेश्वरः श्मशाननिलयः त्र्यक्षः सेतुः अप्रतिमाकृतिः लोकोत्तरस्फटिकालोकः त्र्यम्बकः नागभूषणः अंधकारिः मुखद्वेषी विष्णुकन्धरपातनः हीनदोषः अक्षयगुणः दक्षारिः पूषदन्तभित् धुर्जटिः खण्डपरशुः सकलो निष्कलः अनघः अकालः सकलाधारः पाण्डुराभः मृडोनटः पूर्णः पूर्यिता पुण्यः सुकुमारः सुलोचनः सामगेयप्रियः अक्रूरः पुण्यकीर्तिः अनामयः मनोज्वः तीर्थकरः जटिलः जीवितेश्वरः जीवितान्तकरः नित्यः वसुरेत्तः वसुप्रदः सद्गतिः सत्कृतिः सिद्धिः सज्जातिः खलकंटकः कलाधरः महाकालभूतः सत्यपरायणः लोकलावण्यकर्ता लोकोत्तरसुखालयः चन्द्रसञ्जीवनः शास्ता लोकगूढः महाधिपः लोकबन्धुर्लोकनाथः कृतज्ञः कीर्तिभूषणः अनपायोक्षरः कान्तः सर्वशस्त्रभृतांबरः तेजोमयोद्युतिधरः
लोकानां ग्रणी अणुः शुचिस्मृतिः दुर्जेयः दुरतिकर्मः ज्योतिर्मयः जगन्नाथः निराकारः जलेश्वरः तुम्बवीणः महाकोपः विशोकः शोकनाशनः त्रिलोकपः त्रिलोकेशः सर्वशुद्धिः अधोक्षजः अव्यक्तलक्षणो देवः व्यक्तव्यक्तः विशाम्पतिः वरशीलः वरगुणः सारः मानधनः मयः ब्रह्मा विष्णुः प्रजापालः हंसः हंसगतिः वयः वेधा विधाता धाता सृष्टा हर्ता चतुर्मुख कैलास शिखरावासी सर्वावासी सदागतिः हिरण्यगर्भः द्रुहिणः भूतपालः भूपतिः सद्योगी योगविद्योगी वरदः ब्राह्मणप्रियः देवप्रियो देवनाथः देवज्ञः देवचिन्तकः विष्माक्षः विशालाक्षः वृषदो वृषवर्धनः निर्ममः निरहङ्कारः निर्मोहः निरुपद्रवः दर्पहादर्पदः दृप्तः सर्वर्तुपरिवर्तकः सहस्रजितः सहस्रार्ची स्निग्धप्रकृतिदक्षिणः भूतभव्यभवन्नाथ प्रभवः भूतिनाशनः अर्थः अनर्थः महाकोशः परकार्यैक पंडितः निष्कंटकः कृतानंदः निर्व्याजो व्याजमर्दनः सत्ववान् सत्यकीर्तिः स्नेहकृतागमः अकम्पितः गुणग्राही नैकात्मा नैककर्मकृत सुप्रीतः सुमुखः सूक्ष्मः सुकरः दक्षिणानिलः नन्दिस्कन्धधरः धुर्यः प्रकटः प्रीतिवर्धनः अपराजितः सर्वसत्त्वः गोविन्दः सत्त्ववाहनः अधृतः स्वधृतः सिद्धः पूतमूर्तिः यशोधनः वाराहशृङ्गधृक्शृङ्गी बलवान् एकनायकः श्रुतिप्रकाशः श्रुतिमान् एकबन्धुः अनेककृत श्रीवत्सल शिवारंभः शान्तभद्रः समः यशः भूषयः भूषणः भूतिः भृत्कृत भूतभावन अकम्पः भक्तिकायः कालः नीललोहितः सत्यव्रत महात्यागी नित्यशान्तिपरायणः परार्थवृत्तिर्वरद विरक्तः विशारदः शुभदः शुभकर्ता शुभनामा शुभः स्वयं अनर्थितः अगुणः साक्षी अकर्ता कनकप्रभः स्वभावभद्रः मध्यस्थः शत्रुघ्नः विघ्ननाशनः शिखण्डी कवचीशूली जटिमुण्डी च कुण्डली अमृत्युः सर्वदृक्सिंहः तेजोराशिर्महामणि असंख्येयो प्रमेयात्मा वीर्यवान् वीर्यकोविदः वेद्यः वियोगात्मा परावरमुनीश्वरः अनुत्तमो दुराधर्षः मधुरप्रियदर्शनः सुरेशः शरणं सर्वः शब्दब्रह्मसतां गतिः कालपक्षः कालकालः कङ्कणीकृतवासुकिः
महेश्वासः महीभर्ता निष्कलङ्कः विशृङ्खलः द्युमणिस्तरणिः धन्यः सिद्धिदः सिद्धिसाधनः विश्वतः संवृतः सतुत्यः व्यूढोरस्कः महाभुजः सर्वयोनिः निरातकः नरनारायणप्रियः निर्लेपो निष्प्रपञ्चात्मा निर्व्यङ्ग व्यङ्गनाशनः स्तव्यः स्वप्रियः स्तोता व्यासमूर्तिः निरङ्कुशः निर्वद्यमयोपायः विद्याराशिः रसप्रियः प्रशान्तबुद्धिः अक्षुण्ण संग्रही नित्यसुन्दरः व्याघ्रधुर्य धातृश शाकल्यः शर्वरीपतिः परमार्थगुरुर्दत्तः सूरिः आश्रितवत्सलः सोमः रसज्ञः रसदः सर्वसत्त्वावलम्बनः